प्रपद्येतम् गिरिम् प्राह श्रीनिवासानुकम्पयात् इक्षुसारस्रवन्त्येव यन्मूर्त्या शर्करायितम् प्रपद्येतम् गिरिम् प्राह श्रीनिवासानुकम्पयात् इक्षुसारस्रवन्त्येव यन्मूर्त्या शर्करायितम् विगाहे तीर्थबहुलाम् शीतलाम् गुरुसन्ततिम् श्रीनिवासदयाम्भोधि परीवाह परम्पराम् कृतिनः कमलावासकारुण्ये कान्तिना भजे धत्ते यत्सूक्तिरूपे त्रिवेदी सर्वयोग्यताम् अराशरमुखान् वन्दे भगीरथरजेश्चितान् कमलाकान्तकारुण्ये अशेष विघ्न शमनम् अनीकेश्वरमाश्रजे श्रीमत करुणाबोधौ शिक्षा श्रोत युवोत्थितम् समस्त जननीम् वन्दे चैतन्य स्तन्यदायिनीम् श्रेयसीम् श्रीनिवासस्य करुणामिव रूपिणीम् वन्दे वृषगिरीशस्य महिषीम् विश्वधारिणीम् तत्कृपा प्रतिघातानाम् क्षमया वारणम्यया निशामयतु माम् नीला यद्भोगपटलैर्ध्रुवम् भावितम् श्रीनिवासस्य भक्तदोषेष्व दर्शनम् केकलिया भावितम् श्रीनिवासस्य भक्तदोषेष्व दर्शनम् कमाप्यनवधिम् वन्दे करुणावरुणालयम् दृशशैलतटस्थानाम् स्वयम् व्यक्तिमुपागतम् अकिञ्चन निधिम् श्रोतिम् अपवर्गत्रिवर्गयोः अञ्जनाद्रीश्वरदयाम् अभिष्टोमि निरञ्जनाम् अनुचरशक्त्यादिगुणाम् अग्रेवरबोधविरचितालोकाम् स्वाधीनवृषगिरीशाम् स्वयम् प्रभूताम् ब्रह्मानयामि दयाम् अपि निखिललोकसुचरितमुष्टिन्धय दुरितमूक्षणाजुष्टम् सञ्जीवयतु दये माम् अञ्जनगिरिनाथ रञ्जनी भवति भगवति दये भवत्या वृषगिरिनाथे समाप्लुते तुङ्गे प्रदिघमज्जनानाम् हस्तालम्बो मदगजामृग्यः कृपणजनकल्पलविकाम् कृतापराधस्य निष्क्रियामाद्याम् वृषगिरिनाथ दये त्वाम् विदन्ति संसारतारिणी विबुधाः वृषगिरिगृहमेधिगुणाः बोधबलैश्वर्यवीर्यशक्तिमुखाः दोषा भवेयुरे ते यदि नाम दये त्वया विना भूताः आसृष्टिसन्ततानाम् अपराधानाम् निरोधिनीम् जगतः पद्मासहाय करुणे प्रतिसञ्चर केलिमाचरसि अचितविशिष्टान् प्रलये जन्तूनवलोक्य जातनिर्वेदा करणकलेबरयोगम् वितरसि वृषशैलनाथ करुणे त्वम् अनुगुणदशार्पितेन श्रीधर करुणे समाहित स्नेहात् शमयसि तमः प्रजानाम् शास्त्रमयेन स्थिर प्रदीपेन पुढा वृषाचलपतेः पादे मुखकान्ति पत्रलच्छाया करुणे सुखयसि विनतान् कटाक्ष विटपैः करापचेय फलैः नयने वृषाचलेन्दोः तारा मैत्रीम् दधानया करुणे दृष्टस्त्वयैव जनिमान् अपवर्गमकृष्ट्यपच्यमनुभवति समयो वनते स्तव प्रवाहैः अनुकम्पे कृत सम्प्लवा धरित्रे शरणागत सस्य मालिनीयम् वृषशैलेश कृषीवलम् धिनोति कलजोदधि सम्पद भवत्याः करुणे सन्मति मन्थ संस्कृतायाः अमृतांशमवैमि दिव्यदेहम् मृतसञ्जीवनमञ्जनाचलेन्दोः जलधेरिव सीतता दजे त्वम् वृषशैलाधिपते स्वभावभूता
प्रलयार भटीम नटीम तदीक्षाम प्रसभम ग्राहयसि प्रसत्तिलास्यम प्रणत प्रतिकूल मूल घाति प्रतिघ कोऽपि वृषाचलेश्वरस्य कलमेय वसा पचाय नीत्या करुणे किंकरतां तवोपयाति बहिष्कृत निग्रहान् मिदन्तः कमलाकांत गुणान् स्वतंत्र दादीन अविकल्पम् अनुग्रहं दुहानां भवतीमेव दये भजन्ति संतः कमला निलय स्वया दयालु करुणे निष्करुणा निरूपणे त्वम् अतएव हि तावकाश्रितानां दुरितानां भवति त्वदेव भीतिः चिलंघित शासने शुभीक्ष्णम् दशशैलाधिपतिर्विजृम्भितोऽस्मा पुनरेव दये क्षमा निदानैः भवतीमाद्रियते भवत्यधीनैः करुणे दुरितेषु मामकेश प्रतिकारान्तर दुर्जयेषु खिन्नः कवचायितया त्वयैव शार्ङ्गी विजयस्थानमुपाश्रितो वृषाद्रिम् मयि तिष्ठति दुष्कृताम् प्रधाने मितदोषान् विचिन्वती त्वम् अपराधगणैरपूर्णकुक्षिः कमलाकान्तदये कथम् भवित्री अहमस्म्यपराधचक्रवर्ती करुणे त्वम् च गुणेषु सार्वभौमे विदुषी स्थितिम् ईदृशीम् स्वयम् माम् वृषशैलेश्वर पादसात् कुरु त्वम् अहमस्म्यपराधचक्रवर्ती करुणे त्वम् च गुणेषु सार्वभौमि विदुषी स्थितिम् ईदृशीम् स्वयम् माम् वृषशैलेश्वर पादसात् कुरु त्वम् अचितिलकरणेऽस्मिन्नक्षतश्वासवृत्तौ वपुषि गमनयोग्ये वासमासादयेयम् वृषगिरिकटकेषु व्यञ्जयत्सु प्रतीतैः मधुमथनदये त्वाम् वारिधारा विशेषैः अविदित निजयोगक्षेममात्मानभिज्ञम् पुनरवरहितम् माम् गोप्तु कामादये त्वम् पर्वति चतुरैस्ते बिभ्रमै श्रीनिवासे बहुमतिमनपायाम् विन्दसि श्रीधरण्योः फलवितरणदक्षम् पक्षवाहतानभिज्ञम् प्रगुणमनुविधेयम् प्राप्य पद्मासहायम् महति गुणसमाजे मानपूर्वम् दये त्वम् प्रतिवदसि यथार्हम् पाप्मनाम् मामकानाम् अनुभवितुमघौघम् नालमागामि कालः प्रशमयितुमशेषम् निष्क्रियाभिर्न शक्यम् स्वयमिति हृदये त्वम् स्वीकृत श्रीनिवास शिथिलित भवभीति श्रेयसे जायसे नः अवतरणविशेषैरात्मलीलापदेशैः अवमतिमनुकम्पे मन्दचित्तेषु विन्दन् वृषभशिखरिनाथस्त्वन्निदेशेन नूनम् भजति शरणभाजाम् भाविनो जन्मभेदान् परहितमनुकम्पे भावयन्त्याम् भवत्याम् स्थिरमनुपदिहार्तम् श्रीनिवासो दधानः ललितरुचुषु लक्ष्मी भूमिनीलासु नूनम् कथयति बहुमानम् त्वत्प्रतिच्छन्दबुद्ध्या गिरिसविधेषु व्याजतो वासभाजा दुरितकलुषितानाम् दूयमानादये त्वम् करणविलयकाले कान्तिशीकस्मृतीनाम् स्मरयसि बहुलीलम् माधवम् सावधानाम् दिशि दिशि गतिविद्भिर्देशिकै नीयमाना स्थिरतरमनुगम् स्थानलग्ना गुणैस्त्वम् परिहत वृषशैलम् पारमारोपयन्ति भवजलधिगतानाम् पोतपात्री भवित्री परिमितबलसङ्गात् प्राणिनः किम्पजानाः निगमविपणिमध्ये नित्यमुक्तानुषक्तम् प्रसधनमनुकम्पे प्राप्तवत्या भवत्या वृषगिरिहरिनीलम् व्यञ्जितम् निर्विशन्ति त्वयि बहुमतिः न श्रीनिवासानुकम्पे जगति गतिमिहाज्ञाम् देवि सम्मन्यते यः सखलु विबुधसिन्धौ सन्निकर्षे वहन्त्याम् शमयति मृगतृष्णा वीचिकाभिः पिपासाम् आज्ञाम् ख्यातिम् धनमनुचरानाधिराज्यादिकम् वा
काले दृष्ट्वा कमलवसते रप्यकिञ्चित्कराणी पद्माकांतं प्रनिहितवतीं पालनेनन्यसाध्ये साराभिज्ञा जगति कृतिनः संस्वयन्ते दये त्वाम् अजाहवत्य प्रभृति विभवं प्रेक्ष्य पर्याय दुःखं जन्माकांक्षं हृषगिरिवने जग्मुषां तस्थुषां वा आशासानाः कतिचन विभोस्त्वत्परिष्वङ्गधन्यैः अङ्गीकारं क्षणमभिदये आर्दतुङ्गैरपाङ्गैः नाभिः पद्मस्फुरणसुभगानव्यनीरोत्पलाभा क्रीडाशैलं कमपि करुणे बृण्वतीः वेङ्कटाख्यम् सीता नित्यं प्रसदनवती श्रद्धदानावहाह्या दिव्यागादिज्जयति महती दीर्घिका तावकीना दृष्टे तदितरसुखैर्गम्यते गोष्पदत्वम् सत्यं ज्ञानं त्रिभिरवधिभिर्मुक्तमानन्दसिन्धुम् त्वत्स्वीकारात्तमिह कृतिनः सूरिबृन्दानुभाव्यम् नित्या पूर्वं निधिमिव दये निर्विशत्यञ्जनाद्रौ तारं लब्ध्वा कमपि महतः श्रीनिवासाम्बुराधेः काले काले घनरसवती कालिके वानुकम्पे व्यक्तोन्मेषा मृगपतिगिरौ विश्वमाप्यायन्ति शीलोपज्ञं शरति भवति शीतलं सद्गुणौघम् भीमे नित्यं भवजलनिधौ मज्जतां मानवानाम् आलम्बार्थं ऋषगिरिपतिस्त्वन्निदेशात् प्रयुङ्क्ते प्रज्ञासारं प्रकृतिमहता मूलभागेन दुष्टम् शाखाभेदैः शुभमनघं शाश्वतं शास्त्रपाणिम् विद्वत्सेवा कथकनिकषैर्वीतमङ्काशयानाम् पद्माकान्तप्रणीतिदये तर्पणं ते स्वशास्त्रम् लीलादक्षान् त्वदनवसरे लालयन् विप्रलिप्साम् मायाशास्त्राण्यपि दमयितुम् त्वत्प्रपन्न प्रतीपान् ैवात्प्राप्ते वृषगिरितटम् देहिनि त्वन्निदानात् स्वामिन् पाहि चवसवचने विन्दति स्वापमञ्चम् देहश्रीमान् दिशति करुणे दृष्टिमिच्छम् त्वदीया उद्धातेन श्रुतिपरिषदामुत्तरेणाभिमुख्यम् तेजःसूतिम् सकृतविदजे सम्मताम् यः सखीन्ते शीतोः दारामलभदजन श्रीनिवासस्य दृष्टिम् देहादीनामयमृणताम् देहवत्त्वेऽपि विन्दन् बन्धान्मुक्तो बलिभिरनघैर्पूर्यते तत्प्रयुक्तैः दिव्याहपाङ्गम् निशचिकरुणे एषु सद्देशिदात्मा क्षिप्रम् प्राप्ता वृषगिरिपतिम् क्षत्रबन्ध्वादयस्ते विश्वाचार्य विधिशिवमुखा स्वाधिकारोपरुद्धाः मन्ये माता जडैव सुते वत्सला मादृशे त्वम् अतिकृपणोऽपि जन्तुरधिगम्य दजे भवति अशिथिलधर्मसेतु पदवीं रुचिरामचिरात् अमितमहोर्मिजालमतिलङ्घ्य भवाम्बुनिधिम् भवति वृषाचलेश पदपत्तन नित्यधनी अभिमुखभावसम्पदभिसम्भविनाम् भविना क्वचिदुपलक्षिता क्वचिदभङ्गुरगूढगतिः विमलरसावहा वृषगिरीशधये भवति सपदि सरस्वतीव शमयत्य घमप्रतिघम् अपि करुणे जनस्य तरुणेन्दुविभूषणता अपि कमलासन त्वमपि धाम वृषाद्रिपतेः तरतमतावशेन तनुतेननुते विततिः परहितवर्ष्मणा परिपचेलिमकेलिमथि धृतभुवनाः दजे त्रिविधगत्यनुकूलतरा वृषगिरिनाथपादपरिरम्भवती भवति अविदितवैभवापि सुरसिन्धुरिव तनुते सहृदवहाहमानमपतापमपापमपि समाश्रिता निगमसमाश्रिता निखिललोकसमृद्धिकरे भटदखगोलमुक्तिजगति परितप्तहिता प्रकटिदहं स्यमत्स्य कमठाध्यवतारशता विबुध सरिश्रियं वृषगिरीशदये वहसि जगतिमिदं पजा त्वदितराः सुतजे सरला फलनियमोज्झिता भवति सन्तपनाय पुनः त्वमिह निरङ्कुश प्रशकनादि विभूतिमती
वितरसि देहिना निरवधिं वृषशैल निधिम् सकरुणलौकिक प्रभु परिग्रह निग्रहयोः नियतिमुपाधिचक्र परिवृत्ति परम्परया वृषभमहीधरेश करुणे वितरङ्गयताम् श्रुतिमित सम्पदि त्वयि कथम् भविता विषयः वृषगिरिकृष्णमेघ जनिताम् जनितापहराम् त्वदभिमतिम् सुवृष्टिमुपजीव्य निवृत्त तृषः बहुषु जलाशयेषु बहुमानमपोह्यदये न जहति सत्पथम् जहति चातकवत्कृतिनः सुदयतूलिकाभिरमुणा वृषशैलजुषा शिरसरशिल्पिनैव परिकल्पितचित्रधियः यतिपति यामुनः प्रभृतयः प्रथयन्ति दये जहति हितम् ननस्त्वयि भरण्यसनादधिकम् मृदु हृदये दये मृदितका महिते महिते धृत विबुधे बुधेषु विततात्मधुरे मधुरे वृषहिरिसार्वभौम दयिते मयिते महतीम् भौक निधे निधे भवमूलहराम् लहरीम् अकुः पारैरेकोदक समय वैतण्डिगज वैः अनिर्वाप्याम् क्षिप्रम् क्षपयितुमविद्या ह्यवडबाम् कृपे त्वम् तत्ताधृक्तथिम वृषपृथ्वीधरपतिस्वरूपद्वैगुण्यद्विगुण निज बिन्दु प्रभवसि विविद्धावेताळि विगम परिशुद्धेऽपि हृदये पटु प्रत्याहार प्रभृति पुटपाक प्रचकिताः नमन्तस्त्वाम् नारायण शिखरि कूटस्थ करुणे निरुद्ध त्वद्रोह नृपतिसुत नीतिम् न जहति अन्याधीनः सन् भवति परतन्त्र प्रणमता कृपे सर्वद्रष्टा न गणयति तेषामपकृतिम् पतिस्त्वत्पारार्थ्यम् प्रसयति वृषक्ष्माधरपतिः व्यवस्थाम् वैयाद्यादिति विघटयन्ती विहरसि अपाम् पत्युशत्रूनसहनमुने धर्मनिगडम् कृपे काकश्चैकम् हितमिति हिनस्ति स्मनयनम् विलीन स्वातन्त्र्यो वृषगिरिपतिस्त्वद्विहृतिभिः दिशत्येवम् देवो जनितसुहतिम् दण्डनगतिम् निषादानाम् नेता कपिकुलपतिः कापि शबरे कुचेलः कुब्जासा व्रज युवतयो माल्यकृदिते अमीषाम् निम्नत्वम् वृषगिरिपतेरुन्नतिमपि प्रभूतै श्रोतोभिप्रसभमनुकम्पे समयसि जादृष्टस्तुष्टिम् भजति परमेष्ठीन जपदे महन्मूर्तिरष्टौ विहरति मृडानी परिबृढः बिभर्ति स्वराज्यम् वृषशिखरि शृङ्गारि करुणे सुनासीरो देवासुर समर नासीतसु भटः ते दुग्धो धन्वद्व्यजीत सुधा सिन्धु नयतः सुदाश्रेषान् नित्यम् जनितमतसञ्जीवनदशाः सुदन्ते दान्तेभ्यः श्रुतिवदनकर्पूरगुलिकाः विशुण्वन्तश्चित्तम् वृषशिखरि विश्वम् भरगुणाः जगज्जन्मस्थेम प्रलयरचना केळिरसिकः विमुक्त्येकद्वारम् विघटितकवाटम् प्रणयिना इति त्वय्यायत्तम् द्वितयमुपधीकृत्य करुणे विशुद्धानाम् वाचाम् वृषशिखरिनाथस्तुतिपदम् कलिक्षोभाग्मीलक्षितिकलुषकूलङ्कषज वैः अनुच्छेदैरेते रवणतटवैढम्यरहितैः प्रवाहैस्ते पद्मासहचर परिष्कारिणि कृपे विकल्प्यन्ते नल्पा वृषशिखरिनो निर्झरगणाः इलम् चेतो वृत्ते किमिदमिति विस्मेर भुवनम् कृपे सिंहक्ष्माभकृतमुखचमत्कारकरणम् भरण्यासच्छन्न प्रबलवृजिन प्राभृतभृताम् प्रतिप्रस्थानम् ते श्रुतिनगर शृङ्काटकजुषः विदचिदचित् सत्तास्तेम प्रवृत्ति नियामिका वृषगिरिविभोरिच्छाधा त्वम् परैरपहारता कृपण भरभृत् किम् कुर्वान् प्रभूत गुणान्तरा वहसि करुणे वैचक्षण्यम् मदीक्षण साहसे वृषगिरिपतेर्हृत्या विश्वावतार सहायिनी क्षपित निखिलावद्या देवि क्षमादि निषेविता भुवन जननी पुंसाम् भोगापवर्ग विधायिनी
वितमसि पदे व्यक्तिं नित्यां बिभर्षिदये स्वयं वयमुदयिनः सिद्धाश्चा विष्कृताश्च शुभालयाः विविध विभव व्यूहावासा पदं च पदं विभोः वृषगिरि मुखे श्वेते स्विच्छावधि प्रतिलब्धये दृढ विनिहिता निस्से निस्वं दये निज पर्वभिः हितमिति जगत् दृष्ट्या क्लुप्तैरक्लुप्त फलान्तरैः अमति विहितेः अन्यैर्धर्मः इतेश्च यदृच्छया परिणत बहुच्छद्मा पद्मा सहाय दये स्वयं प्रतिशसि निजाभिप्रेतं न प्रशाम्यत पत्रपा पिधिजिवेनैश्वर्यात्मानभूतिरसेर्जनात् अहृदयमिहोवच्छन् जेषामसङ्गदशार्थिने त्रिषित जनता तीर्थस्थान क्रम क्षपितैरसा वितरसि दये पीतातङ्का वृषाद्रिपते पदम् वृषगिरिसुधा सिन्धो जन्तुर्दये निहितस्त्वया भवभयवदिहितापच्छित्ये भजन्न घमर्षणम् मुषिद कलुषो मुक्तेरग्रेशरैरभिपूर्यते स्वयमुपनतैः स्वात्मानन्द्य प्रभृत्यनुबन्धिभिः अनितरजुषावन्तर्मूले कपाहज परिप्लवे कृतविदनघाविच्छित्यैषाम् कृपे यमवश्यताम् प्रपदन फल प्रत्यादेश प्रसंग विवर्जितम् प्रतिविधिमुपाधत्से सार्धम् ऋत्रभृषाद्रिहितैषिणा किलैनाम् शास्त्रार्थानाम् फलाय निवेशिते सुरपितृगणेः निर्वेशात् प्रागपि प्रलयम् गते अधिगत वृषक्ष्मा भृन्नाथामकाल वशं वदाम् प्रतिभुवमिह व्याचक्युस्त्वाम् कृपे निरुपप्लवाम् मधुपसदनादद्यश्वोः वा महाप्रलये पिवा वितरति निजम् पादाम् भोजम् मृषाचलशेखरः तदिह करुणे तत्तत्क्रीडा तरङ्ग परम्परा तरतमतया दुष्टायास्ते दुरत्ययताम् विदुः रणिहितधिजाम् त्वत्संवृत्ते वृषाद्रिशिखामण प्रसृवरसुधाधाराकारा प्रसीदति भावना दृढमिति तये दत्तास्वादम् विमुक्तिवलाघकम् निभृतगरुतो निध्यायन्ति स्थिराशय चातकाः कृपे विगतवे रजा कृतसमग्रपोषैः स्वजा कलिज्वलन दुर्कृते जगति कालमेघायितम् वृषक्षितिधरादिषु स्थितिपदेषु सानुप्लवैः वृषाद्रिपतिविग्रहैर्व्यपघताखिलावग्रहैः रसोज विविधम् जगत् तदभिवृद्धये स्वन्दजे समीक्षण विचिन्तन प्रभृतिभिः स्वयम् तादृशैः विचित्र गुणचित्रिताम् विविध दोष वैदेशिकीम् वृषाचलपते स्तनम् विशसि मत्स्य कूर्मादिकाम् युगान्तसमयोचितम् भजति योगनिद्रारसम् वृषक्षितिभृतेश्वरे विहरणक्रमाज्जाग्रते सटा पटल भीषणे उदीर्ण चतुरत्नवी कदनवेदिनी मेदिनीम् समुद्धृतवती दये तदपि जुष्ट्रया दंश्रया तथा पटल भीषणे सरभसाट्टहासोद्भटे पुरत्कृति परिस्फुटभ्रुकुटिके वक्त्रे कृते दये वृषगिरीशितुर्दनुजडिम्भदत्तस्तना सरोज सदृशा दृशा समुदिता कृतिर्दृश्यसे प्रसक्रमधुना विधि प्रणिहितैः स्वपरियोधकैः समस्त दुरितच्छिदा निगम गन्धिना त्वम् दये अशेषम् अविशेषद त्रिजगदञ्जनाद्रीषितुः चराचरमचीकरश्चरण पङ्कजेनाङ्कितम् परश्वधनपोधन प्रधन सत्रतूपाकृत क्षितीश्वर पदुक्षर क्षतज कुङ्कुमस्थासकैः वृषाचल दयालुना ननु विहर्तुमालिप्यथाः निधाय हृदये दये निहत रक्षितानाम् हितम् कृपे कृत जगद्धिते कृपण जन्तु चिन्तामणे रमासहचरम् तथा रघुधुरीणयम् चात्मया व्यभज्यत सरित्पतित् सकृत वेक्षणात् तक्षणात् प्रकृष्ट बहुपातक प्रशम हेतुना सेतुना हे पर्वत स्वजा वृषगिरी शितुः क्रीडितम् जगद्धितमशेषतस्त्वदितमित्थमर्थाप्यते
मत चल परच्युत प्रणत दुष्कृत प्रेक्षित हत प्रबल दान वैर्लधर से हेलाशत प्रभूत विबुधद्विषद्भरण खिन्न विश्वं भराभरावनयन छला त्वमवतार्य लक्ष्मीधरम् निराकृतवती दये निगमसौध दीपश्रिया विपश्चित विहीतया जगति गीतयांधम तमः गृहाद्रिहयसा दिन प्रबलदो मनुत्प्रेङ्खितः द्विषात्कुटतटि गुणस्तदवशेष संस्कारवान् करिष्यति दये कलि प्रबल धर्म निर्मूलनः पुनः कृत युगान्कुरं भुवि कृपान धाराधरः विश्वोपकारमिति नाम सदा दुहानाम् अद्यापि देवि भवति मवधीरयन्तम् नाथे निवेशय वृषाद्रिपते दये त्वम् न्यस्तस्वरक्षण भरम् त्वयि मां त्वयैव नैसर्गिकेन तरसा करुणेन नियुक्ता निम्नेतरेऽपि मयि च विदतिर्यदि स्यात् विस्मापये दृशगिरीश्वरमप्यवार्य लीलातिलङ्घनदशेव महाम्बुराशेः विज्ञातशासनगतिर्विपरीतवृच्चा वृद्धादिभिः परिचिताम् पदवीम् भजामि एवं विधे वृषगिरीशदये मयि त्वम् दीने विभो शमयदण्डदरत्वलीलम् मासाहसोक्तिधनकञ्चुकवञ्चितान्यः पश्चत्सु तेषु विदधाम्यति साहसानि पद्मासहाय करुणे नरुणत्सि किं त्वम् घोरम् कुलिङ्ग शकुनेरिव चेष्टितम् मे क्षेपमर्हति दरे विपलाः इतेऽपि व्याजम् विभाव्य मृषशैलपतेर्विहारम् स्वाधीनसत्त्वशरणे स्वयमत्र जन्तौ द्राघीयसि दृढतरा गुणवा गुरा त्वम् सन्तन्यमानमपराधगणम् विचिन्त्य द्रश्यामि हन्त भवती च विभावयामि अह्नाय मे वृषगिरीशदये जघीमा आशीविषग्रहणकेलि निभामवस्थाम् औत्सोक्यपूर्वमुपहृत्य महापराधान् मातप्रसादयितुमिच्छति मे मनस्त्वाम् आलिह्यतान् निरवशेषमलब्धतृप्तिः ताम्यस्यहो वृषगिरीश धृता दये त्वम् जस्यादृशा जलपति प्रतिघेऽपि न त्वाम् धर्मोपतप्तैव शीतलता मुदन्मान् सामामरुन्तुद भरण्यसनानुवृत्तिः तद्भीक्षणैः स्पृशदये तव केलि पद्मैः दृष्टेऽपि दुर्बलधियम् दमनेऽपि दृप्ताम् स्नात्वापि धूलिरसिकम् भजनेऽपि भीमम् भद्वा घृधानविषशैलपतेर्दये माम् त्वद्वारणम् स्वयमनुग्रह शृङ्खलाभिः नातः परम् किमपि मे श्रीनाथनीयम् मातर्तये मयि गुरुष्व तथा प्रसादम् बद्धादरो वृषगिरि प्रणयी यथासौ मुक्तानुभूतिमिह दास्यति मे मुकुन्दः परम् किमपि मे श्रीनाथनीयम् मातर्दये मयि कुरुष्व तथा प्रसादम् भद्रादरो वृषगिरि प्रणयी यथासौ मुक्तानुभूतिमिह दास्यति मे मुकुन्दः निश्चीमवैभवजुषाम् मिषताः गुणानाम् स्तोतुर्दये वृषगिरिः शगुणेश्वरीम् त्वाम् तैरेव नूनमवशैरभिनन्दितम् मे सत्यापितम् तव बलात् कुतो भयत्वम् अद्यापि तद्वृषगिरीशदरे भवत्याम् आरम्भमात्रमनिदम् प्रथमस्तुतीनाम् सन्धर्षदस्वपर निर्वहना सहेताः मन्दस्य साहसमिदम् त्वयि वन्दिनो मे सोदरे त्वदनुभावमहापुराश काचेः तथ प्रभृतजोऽपि परम् तटस्थाः तत्रावतीर्णमतलस्पृशमाप्लुतम् माम् पद्मापतेः प्रगसनोचितमाद्रियेथाः अनन्तदेशिकपदे विनिवेश्य बालम् देवो दया शतकमेतदवादयन्मा वैहारिकेन विधिना समये गृहीतम् दीना विशेषमिव वेङ्कटशैलनाथः वेदान्तदेशिकपदे विनिवेश्य बालम् देवोदया शतकमेतदवादयन्मा वैहारिकेन विधिना समये गृहीतम्
वीणा विशेषमिव वेंकटशैलनाथः श्रीनिवासानुकम्पा अविदथ विषयत्वात् विश्वं प्रीणयन्ति विविध कुशल नीवी वेंकटेश प्रसूता सुतिरियमनवध्या शोभते सत्वभाजाम् मिदमुदारं सम्यगभ्यस्यमानान् ऋषगिरिमधिरोक्य व्यक्तमालोकयन्ति अनितर शरणानाम् आधिराज्येऽभिषिञ्चेत् शमित विमत पक्षा शार्ङ्ग धन्वानुकम्पा स्वानुग्रह महतरम् यदृजत् स्वर्गावर्गाम् सुधा सत्रीजीमिति वेङ्कटेश्वर कविः भक्त्या दयामस्तुता पद्यानामिह यद्विधेय भगवत् सङ्कल्प कल्पद्रुमात् झञ्झामारुत धूत चूत नयतः सम्पाति कोऽयम् क्रमः आमं सन्तमिध करं विद गुणावज्ञानि वज्ञानि नः कस्यास्मिन् शतके शतम् भुगदके दोषश्रुतिम् खाप्यते निष्पत्योह वृषाद्रिनिर्झर झरत्कारच्छलेनोच्छलन् दीनालम्बन दिव्य दम्पति दया कलोल कोलाहलः नमं सन्तमिध करं विद गुणावज्ञानि वज्ञानि नः कस्यास्मिन् शतके शतम् भुगदके दोषश्रुतिम् खाप्यते निष्पत्योह वृषार्द्रिनिर्झर झरत्कारच्छलेनोच्छलन् दीनालम्बन दिव्य दम्पति दया कल्लोल कोलाहलः